ऐं क्रीं गोत्रे नमः। ॐ ऐं क्रीं गवाम्। ॐ ऐं क्रीं सहस्रार्घ्यसिंहाय नमः। ॐ ऐं क्रीं सोमसूर्याग्निनेनाय नमः। ॐ ऐं क्रीं ॐ ऐं क्रीं सर्वयोने नमः। ॐ ऐं क्रीं सर्वत्रिकण्डे नमः। ॐ ऐं क्रीं त्रैलोक्यमोहनचक्रस्वामिन्ये नमः। ॐ ऐं क्रीं प्रकटयोगिने नमः। ॐ ऐं क्रीं कामाकर्षिण्ये नमः। ॐ ऐं क्रीं बुद्ध्याकर्षिण्ये नमः। ॐ ऐं क्रीं अहङ्काकर्षिण्ये नमः। ॐ ऐं क्रीं सत्ताकर्षिण्ये नमः। ॐ ऐं क्रीं स्पर्शाकर्षिण्ये नमः। ॐ ऐं क्रीं रूपाकर्षिण्ये नमः। ॐ ऐं क्रीं रसाकर्षिण्ये नमः। ॐ ऐं क्रीं गन्धाकर्षिण्ये नमः। ॐ ऐं क्रीं चित्ताकर्षिण्ये नमः। ॐ ऐं क्रीं धैर्याकर्षिण्ये नमः। ॐ ऐं क्रीं स्मृत्याकर्षिण्ये नमः। ॐ ऐं क्रीं नामाकर्षिण्ये नमः। ॐ ऐं क्रीं बीजाकर्षिण्ये नमः। ॐ ऐं क्रीं आत्माकर्षिण्ये नमः। ॐ ऐं क्रीं अमृताकर्षिण्ये नमः। ॐ ऐं क्रीं शरीराकर्षिण्ये नमः। ॐ ऐं क्रीं सर्वसापरिपूर्णचक्रस्वामिन्ये नमः। ॐ ऐं क्रीं गुप्तयोगिने नमः। ॐ ऐं क्रीं अनङ्गकुटमे नमः। ॐ ऐं क्रीं अनङ्गमेखले नमः। ॐ ऐं क्रीं अनङ्गमदने नमः। ॐ ऐं क्रीं अनङ्गमदनाथने नमः। ॐ ऐं क्रीं अनङ्गरैभे नमः। ॐ ऐं क्रीं अनङ्गवेगिने नमः। ॐ ऐं क्रीं अनङ्गाङ्कुशे नमः। ॐ ऐं क्रीं अनङ्गपालिने नमः। ॐ ऐं क्रीं सर्वदक्षोभचक्रस्वामिन्ये नमः। ॐ ऐं क्रीं गुप्ततरयोगने नमः। ॐ ऐं क्रीं सर्वदक्षोभिन्ये नमः। ॐ ऐं क्रीं सर्वविद्रावण्ये नमः। ॐ ऐं क्रीं सर्वाकर्षिण्ये नमः। ॐ ऐं क्रीं सर्वाह्लादिन्ये नमः। ॐ ऐं क्रीं सर्वसम्मोहिन्ये नमः। ॐ ऐं क्रीं सर्वस्तम्भिन्ये नमः। ॐ ऐं क्रीं सर्वशृंभिन्ये नमः। ॐ ऐं क्रीं सर्वशङ्कर्ये नमः। ॐ ऐं क्रीं सर्वरञ्जन्ये नमः। ॐ ऐं क्रीं सर्वोन्मादिन्ये नमः। ॐ ऐं क्रीं सर्वार्थसारिके नमः। ॐ ऐं क्रीं सर्वसम्पत्तिपूर्णे नमः। ॐ ऐं क्रीं सर्वमन्त्रमय्ये नमः। ॐ ऐं क्रीं सर्वद्वन्द्वक्षयङ्कर्ये नमः। ॐ ऐं क्रीं सर्वसौभाग्यदारविक्रस्वामिन्ये नमः। ॐ ऐं क्रीं सम्प्रदानयोगिने नमः। ॐ ऐं क्रीं सर्वसिद्धिप्रदे नमः। ॐ ऐं क्रीं सर्वमन्त्रप्रदे नमः। ॐ ऐं क्रीं सर्वप्रियङ्कर्ये नमः। ॐ ऐं क्रीं सर्वमङ्गलाकारण्ये नमः। ॐ ऐं क्रीं सर्वकामप्रदे नमः। ॐ ऐं क्रीं सर्वदुःखमोचन्ये नमः। ॐ ऐं क्रीं सर्व।